या देवी सर्वभूतेषु सुधारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु इच्छारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विक्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु इन्द्राणीमधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सतत तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या प्रीत्यमेत व्यासपत्यः स्थितः जगतं नमस्तस्यै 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 नमो नमः। स्तुतासुरः पूर्वमभीष्ट संश्रयः तथा सुरेन्द्रणा दिनेषु सेवितः करोतु सानः शुभहेतुरीश्वरी शुभानि भद्राणि भवन्तु चापदः। या सम्प्रयन्तः सौंत्यदत्यापितः रश्माभिरीशः च सुरन्यमासते। या चास्मिता तच्छमवेव हन्ति नः सर्वभागो भक्तिविनम्रमूर्ति इभ्यं धिमम्। या देवी सर्वभूतेषु मां शक्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। जय माँ भवानी शेरावाली कोटि बार प्रणाम। सुनने में अच्छा लगे तो लाइक जरूर करना। जय हरे माँ भवानी जगदम्बा सबका जगत कल्याण करना।